संस्कृत ईपीजी पाठशालायां भवतां सर्वेषां हार्दं स्वागतम्। मम नाम रमेश कुमार पाण्डेयः। अहं श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य कुलपतिः अस्मि। अद्य अस्मिन् पाठे वयं ध्वन्यालोकम् अधिकृत्य चर्चां कुर्मः। तत्र आदौ ध्वन्यालोककारस्य आनन्दवर्धनस्य परिचयम् अधिकृत्य ततः परं ध्वन्यालोकस्य कारिकावृत्तिभागम् अधिकृत्य वयं चर्चां कुर्मः। अत्र ये पाठ्यांशविषयाः भविष्यन्ति तेषु आदौ प्रस्तावना, अनन्तरम् आनन्दवर्धनस्य समयः स्थानञ्च, कारिकावृत्तिलेखकविमर्शः, आनन्दवर्धनस्य कृतयः, आनन्दवर्धनस्याचार्यत्वम्, आनन्दवर्धनस्य दर्शनं पाण्डित्यञ्च, काव्यतत्त्वसमाहारे समुन्मेषे च आचार्य आनन्दवर्धनस्य अवदानम्। इदानीं प्रस्तावना प्रारभ्यते। तत्र आदौ आनन्दवर्धनस्य परिचयः। काव्यशास्त्रस्य परम्परायाम् आनन्दवर्धनः अत्यन्तं प्रशस्तः आचार्यः अस्ति। साहित्यशास्त्र परम्परायाम् अस्य ग्रन्थः ध्वन्यालोकः वस्तुतः युगप्रवर्तको ग्रन्थः वर्तते। अयं ग्रन्थः काव्यालोकः तथा च साहित्यालोक इति नाम्ना अपि कैश्चित् आचार्यैः सङ्केतितः विद्यते। भारतीयकाव्यशास्त्रचिन्तनयात्रायां ध्वनिसिद्धान्तः मध्ये विराजते। अस्मात् पूर्वस्य काव्यशास्त्रस्य चिन्तनम् आनन्दवर्धनम् अधिकृत्य प्रवर्तते। ध्वनिसिद्धान्तः काव्यशास्त्रेषु प्रायशः चर्चायाः विषयो जातः। मम्मट, विश्वनाथ, पंडितराज प्रभृतिभिः अयं सिद्धान्तः समर्थितः। ध्वन्यालोककारस्य महत्त्वं स्वीकुर्वता आचार्येण राजशेखरेण यत् प्रोक्तं तत् पद्यं सूक्तिमुक्तावल्याम् एव विद्यते। ध्वनिनातिगभीरेण काव्यतत्त्वनिवेशिना आनन्दवर्धनः कस्य नासीदानन्दवर्धनः। ध्वन्यालोकस्य दीपशिखा टीकाकारः डॉक्टर चंडिका प्रसाद शुक्लः कथयति, साहित्यशास्त्रे अस्य महतो ग्रन्थस्य तदेव स्थानं विद्यते यदस्थानं व्याकरणशास्त्रे पाणिनेः अष्टाध्याय्याः तथा च वेदान्तदर्शने बादरायणस्य ब्रह्मसूत्राणां वर्तते। पुनश्च स वक्ति अस्मिन् ध्वन्यालोके ग्रन्थे येषां सिद्धान्तानां प्रतिपादनं कृतं वर्तते तेषाम् एव समर्थनं, व्याख्यानञ्च, तेषां सिद्धान्तानाम् अनुसरणञ्च अभिनवगुप्त, मम्मट, हेमचंद्र, विश्वनाथ, पंडितराज जगन्नाथादि प्रभृतयः धुरीणाः साहित्यमनीषिणः अकुर्वन्। अनेन ग्रन्थरत्नेन गुण, रीति, अलङ्कारादि काव्याङ्गानां यथोचितं मूल्याङ्कनं विधाय काव्ये तेषाम् उचितस्य स्थानस्य व्यवस्था व्यधायि, तथा च काव्यस्य यद्वास्तविकं सौन्दर्यं तस्य परीक्षणस्य दृष्टिः प्रदत्ता। अस्मिन् विषये पंडितराजेन उक्तं, ध्वनिकृताम् अलङ्कारसरणि व्यवस्थापकत्वाद् इति। एवं काव्यशास्त्रस्य प्रशस्तः आचार्यः आनन्दवर्धनः, तस्य च ग्रन्थः ध्वन्यालोकः सिद्ध्यते। अस्य आचार्यस्य पितुः नाम नोणः अथवा नोणोपाध्यायः आसीत्। देवीशतके यथोक्तं, देव्याः स्वप्नोदगमादिष्ट देवी शतक संज्ञया
देशितानुपमामाधा ततो नोणसुतो नुतिम्। आनन्दवर्धनस्य समयः स्थानञ्च। आनन्दवर्धनः कविः अपि आसीत्, आचार्यः अपि आसीत्। कविरूपेण अस्य उल्लेखः कल्हणेन स्वकीये ग्रन्थे राजतरङ्गिण्यां विहितः। तथा विल्हणेन आनन्दवर्धनस्य स्थितिः काश्मीरनरेशस्य अवन्तिवर्मणः राज्यकाले प्रतिपादिता। मुक्ताकणः शिवस्वामी कविरानन्दवर्धनः प्रथां रत्नाकरश्चागात् साम्राज्येऽवन्तिवर्मणः। एतेन प्रतीयते यत् आनन्दवर्धनः मूलतः कश्मीरनिवासी। अवन्तिवर्मणः राज्यकालतः ख्रीष्टशताब्द्याः नवमशताब्द्याम् एव आसीत्। अतो विद्वद्भिः नवम्यां ख्रीस्तशताब्द्याम् उत्तरार्धे अस्य स्थितिः स्वीकृता। जल्हणेन सूक्तिमुक्तावल्यां संदिग्धतया राजशेखरस्य कानिचित् पद्यानि उद्धृतानि। तेषु एकम् इदम् अस्ति। ध्वनिनातिगभीरेण काव्यतत्त्वनिवेशिना आनन्दवर्धनः कस्य नासीदानन्दवर्धनः। अस्मिन् पद्ये आनन्दवर्धनः आचार्यः ध्वनिप्रवर्तकत्वेन प्रतिपादितः। एतदतिरिक्तं राजशेखरस्य काव्यमीमांसायाम् आनन्दवर्धनस्य मतानि अपि सङ्केतितानि सन्ति। तद्यथा प्रतिभाव्युत्पत्त्योः प्रतिभा श्रेयसी इत्यानन्दः, तदाह अव्युत्पत्तिकृतो दोषः शक्त्या संव्रियते कवेः, यस्त्वशक्तिकृतस्तस्य स झटित्येवावभासते। राजशेखरस्य समयः अपि सुनिश्चितः विद्यते। देवो यस्य महेन्द्रपालनृपतिः शिष्यो रघुग्रामणीः। बालभारतस्य अनेन कथनेन राजशेखरो महेन्द्रपालस्य गुरुः उपाध्यायः आसीत् इति प्रतीयते। कन्नौजशासकस्य महेन्द्रपालस्य शिलालेखः सप्तोत्तरनवशत ख्रीस्तशताब्दस्य वर्तते। राज्ञाम् इतिहासः प्रायः सुनिश्चितो भवति। पुनः अत्र शिलालेखे अपि उल्लेखः समयस्य विद्यते। अतो ध्वनिकारस्य आनन्दवर्धनस्य समयः नवम्यां ख्रीस्तशताब्द्याः उत्तरार्धे निश्चितः भवति। अतः परं प्रशस्त आचार्यः आनन्दवर्धनः तस्य च ग्रन्थस्य उल्लेखः सर्वैः एव आचार्यैः प्रायशः कृतः। तद्यथा रुय्यकस्य अलङ्कारसर्वस्वटीकाकारेण समुद्रबन्धेन रुय्यकस्य पूर्ववर्तिनां पञ्चसिद्धान्तानां प्रवर्तकानां समुल्लेखं कुर्वता तेषु ध्वनिसिद्धान्तप्रवर्तकः आनन्दवर्धनः स्वीकृतः। महिंभट्टः ध्वन्यालोके प्रतिपादितस्य ध्वनिसिद्धान्तस्य खण्डनम् अकरोत्। स्वकीये व्यक्तिविवेके ग्रन्थादौ स कथयति यत् अनुमानेन्तरभावं सर्वस्यैव ध्वनेः प्रकाशयितुं व्यक्तिविवेकं कुरुते प्रणम्य महिमा परां वाचम्। अन्यत्र अपि यत्रार्थः शब्दो वा तमर्थमुपसर्जनीकृतस्वार्थौ सारभूतो ह्यर्थः स्वशब्देनाभिधेयत्वेन। राजानकेन कुन्तकेन अपि आनन्दवर्धनस्य गाथा उद्धृता। ताला जाअन्ति गुडा जालादे सहि अहेयि धेप्यन्ति। अर्थान्तरसंक्रमितवाच्य उदाहरणे गाथा इयं तथा च स्निग्धश्यामलकान्तिलिप्तवियतो विल्लत्वलाका घनाः इति उदाहरणद्वयम् आनन्दवर्धनेन प्रदत्तम्। स्निग्धश्यामल इति पद्यं कुन्तकेन पदवक्रतायाः उदाहरणे प्रदत्तम्। अतः आनन्दवर्धनस्य समयः
नवमशतकस्य प्रारम्भे वर्तते। उक्तैः सन्दर्भैः सुसिद्धं यत् आनन्दवर्धनः एकः युगान्तकारी काव्यशास्त्री यस्य प्रभावः पश्चाद्वर्तिषु काव्यशास्त्रीयाचार्येषु दृश्यते। ध्वन्यालोकस्य कारिकावृत्तिलेखकविमर्शः इदानीं प्रस्तूयते। ध्वन्यालोकस्य रचनायां त्रयः अंशाः विद्यन्ते। मूलाः कारिकाः, वृत्तिः, परिकरश्लोकाश्च। उदाहरणे तु तं समयं यावत् प्रणीतानां ग्रन्थानां संस्कृतप्राकृतयोः श्लोकाः गाथाश्च समुदाहृताः, क्वचित् स्वस्य च विषमबाणलीलादिग्रन्थस्य अपि गाथाः समुदाहृताः सन्ति। किन्तु कारिकायाः वृत्तेः च प्रणेतृविषये प्रश्नः अयम् उदेति यत् एकेन आनन्दवर्धनेन कारिकाः वृत्तयः च प्रणीताः अथवा कारिकाकारः अन्यः, वृत्तिकारश्च अन्यः। अस्मिन् विषये ध्वन्यालोकस्य उत्तरवर्तिनः ग्रन्थकाराः यैः ध्वन्यालोकस्य कारिकाः, वृत्तिभागाः, सिद्धान्ताः च समुदाहृताः तेषु वर्गद्वयं विद्यते। एकः वर्गः कारिकावृत्तिकारयोः भेदं मनुते, अन्यः वर्गः कारिकावृत्तिप्रणेतृरूपेण एकमेव आचार्यं स्वीकरोति। प्राचीनेषु एव आचार्येषु श्रीमदभिनवगुप्तपादाचार्यः यः ध्वन्यालोकस्य लोचनटीकाम् अकरोत् स कारिकाकारं वृत्तिकारं च पृथक् पृथक् मनुते। स लोचनटीकायां कारिकायाः रचयितारं कारिकाकारः कारिकाकृत् अथवा मूलकृत् इति कथयति। तथा च वृत्तिरचयितारं वृत्तिकारः वृत्तिकृत् शास्त्रकारः अथवा ग्रन्थकारः इति कथयति। यद्यपि अभिनवगुप्तपादाः स्वस्यां नाट्यशास्त्रस्य अभिनवभारत्यां टीकायां क्वचिच्च लोचनटीकायाम् अपि एतादृशानि वाक्यानि कथयन्ति यैः स कारिकाकारे वृत्तिकारे च भेदं न करोति इति प्रतीयते। किन्तु लोचन उक्तिषु स प्रायः कारिकाकारे वृत्तिकारे च भेदं करोति। व्यक्तिविवेककारेण महिमभट्टेन ध्वनिकारस्य वचनानि अनुमाने अन्तर्भावम् उद्दिश्य समीक्षितानि। स कारिकावृत्तिकारयोः भेदं न मनुते। अन्ये प्रतिहारेन्दुराज, कुन्तक, क्षेमेन्द्र, मम्मट, हेमचंद्र, विश्वनाथ, जगन्नाथ प्रभृतयः कारिकाकार वृत्तिकारयोः भेदप्रतिपादने न जागरूकाः दृश्यन्ते। एते प्रायशः केवलं ध्वनिकारशब्दं प्रयुञ्जानाः प्राप्यन्ते। अर्वाचीनेषु विद्वत्सु अपि कारिकाकार ध्वनिकार विषये ऐक्यमत्यं नास्ति। महामहोपाध्याय कुप्पुस्वामी शास्त्री, डॉक्टर ए शंकरन, डॉक्टर शातकरी मुखर्जी, डॉक्टर के.सी. पांडेयः, आचार्य रेवा प्रसाद द्विवेदी, डॉक्टर चंडिका प्रसाद शुक्लः, डॉक्टर के. कृष्णमूर्तिश्च एक एव कारिकावृत्तिकाराः इति मन्यन्ते। किन्तु डॉक्टर भुल्लर, आचार्य जयकेवी, डॉक्टर कीथः, महामहोपाध्याय डॉक्टर वी काणे, डॉक्टर एस.के. डे, प्रोफेसर एस.वी. भट्टाचार्यः इत्यादयः उभयोः पृथक् पृथक् मन्यन्ते। वस्तुतः इयं भ्रान्तिः विशेषरूपेण अभिनवगुप्तस्य लोचनटीकया समुत्पन्ना, यत्र कारिकाकारः वृत्तिकारश्च इति रूपेण उल्लेखः विद्यते।
वस्तुतः नास्ति अत्र वास्तविकः कश्चनापि वृत्तिकृत् टीकाकृतोः भेदः, अपि तु आचार्यस्य एषा व्याख्यानपद्धतिः। अतः अभिनवगुप्तपादस्य व्याख्यानशैलीं न जानन्तः समीक्षकाः ध्वन्यालोकस्य कारिकावृत्तिकर्तृत्वयोः भेदम् अनुभवन्ति प्रकाशयन्ति च। परम्पराम् अनुरुन्धानाः तात्पर्यज्ञाः तु अविकलो ध्वन्यालोको राज्ञः आनन्दवर्धनस्य एव रचना इति सिद्धान्तयन्ति। एवं कारिकावृत्तिकारपार्थक्यं भवतु नाम विवादविषयः, किन्तु बहवो विषयाः ध्वन्यालोके सन्ति ये केवलं वृत्तौ प्रोक्ताः, ते कारिकासु न सन्ति। यथा प्रथमोद्योते ध्वनेः अभाववादिनाम् उल्लेखः उत्तरकारिकासु नास्ति, केवलं त्रयोदश्याः कारिकायाः वृत्तौ अस्ति। पुनः भाक्तवादिनाम् उत्तरं कारिकया प्रदत्तं, किन्तु अलक्षणीयतावादविवेचनं केवलं वृत्तौ अस्ति। इत्थं तदैव सङ्गतं यदा उभयोः कर्ता एक एव स्यात् इति दीपशिखाटीका कर्तुः आचार्य चण्डिकाप्रसादशुक्लस्य मतं। स्वकीये आनन्दवर्धन इति हिंदी ग्रंथे आचार्य रेवाप्रसाद द्विवेदिना कारिका वृत्तिकार भेद विषये विस्तृतं समीक्षणं कृतं। निष्कर्षतः तेनोक्तं यत् कारिकायाः वृत्तेः च रचयिता अभिन्नः, अर्थात् आनन्दवर्धनेन कारिका तद्वृत्तिश्च लिखिते भेदस्य दृष्टिः अभिनवगुप्तेन प्रदत्ता। वस्तुतः ध्वन्यालोकस्य कारिकाकारः वृत्तिकारश्च एक एव, आनन्दवर्धनः। आचार्याः सारतया कारिकाः सूत्राणि वा प्रथमतः रचयन्ति, पुनः तत् अर्थप्रतिपादनपूर्वकं यत् कारिकासु न प्रतिपादितं तदपि योजयन्ति। प्रतिभाशालिनी नवनोन्मेषः स्वाभाविकः। अतः कारिका प्रणयनानन्तरं ये नूतनाः विचाराः समुद्भवन्ति तेषामपि समायोजनं वृत्त्यादौ आचार्याः कुर्वन्ति। अतः ध्वन्यालोकस्य कारिकावृत्तिकारः एक एव। सहृदयमनः प्रीतये इति प्रथमकारिकांश व्याख्याने सहृदयानाम् आनन्दो मनसि लभतां प्रतिष्ठाम् इति कथनेन अपि स्वनाम्नः श्लेषमाध्यमेन संकेतः अकारि। वस्तुतः सहृदयनामकः न कश्चित् आचार्यः, अपि तु सहृदयशब्दः हि येषां काव्यानुशीलनाभ्यासवशात् विशदीभूते मनोमुकुरे वर्णनीयतन्मयी भवनि योग्यता ते स्वहृदयसंवादभाजः सहृदयाः इति। अस्मिन् अर्थे अत्र प्रयुक्तः भावकः, भावुकः, रसिकः, सामाजिकः, प्रमाता इत्यादि रूपेण अस्य प्रयोगः भवति। अन्ततः ध्वनितत्त्वस्य व्याकृतेः श्रेयः स्वस्मै नाम्ने एव ददाति। एतेन प्रतीयते यत् समग्रस्य ग्रन्थस्य कर्ता आनन्दवर्धन एव अस्ति। सत्काव्यतत्त्वनयवर्त्म चिरप्रसुप्त कल्पं मनसु परिपक्वधियां यदासीत् तद्व्याकरोत् सहृदयोदयलाभहेतो रानन्दवर्धन इति प्रथिताभिधानः। केषुचित् संस्करणेषु वृत्तौ एतादृशः श्लोकः प्राप्यते यस्मिन् समस्तं विवेचनं स्वस्य एव प्रतिपादितं सिद्ध्यति इति काव्यार्थविवेकोऽयं चेतश्चमत्कृतिविधायी सूरभिरनुसृतसारै रसमदुपज्ञो न विस्मार्यः। अतः कारिकावृत्तिकार एक एव आस्ते इति सिद्ध्यति। आनन्दवर्धनस्य कृतयः इदानीं विवेचिताः सन्ति। ध्वन्यालोकस्तु आनन्दवर्धनस्य प्रसिद्धतमः ग्रन्थः, यस्य चर्चा
तत् निर्मितिकालतः अद्यावधि यावत् प्रचलन्ती तिष्ठति। अन्ये अपि प्रायः 5 ग्रन्थाः श्रूयन्ते। तेषु प्रथमः अर्जुनचरितमहाकाव्यं, देवीशतकं, विषमबाणलीला, तत्त्वालोकः, धर्मोत्तमावृत्तिश्च। एतेषु केवलं देवीशतकम् उपलब्धम् अस्ति। अन्ये ग्रन्थाः सङ्केतिताः किन्तु इदानीं यावत् अनुपलब्धाः तिष्ठन्ति। अर्जुनचरितस्य विषमबाणलीलायाः च उल्लेखः ध्वन्यालोके कृतः। विषमबाणादितः ध्वन्यालोके उदाहरणानि दत्तानि सन्ति। कविरूपेण अपि आनन्दवर्धनस्य प्रसिद्धिः अस्ति। कविः आनन्दवर्धनः इति रूपेण विल्हणो राजतरङ्गिण्याम् अस्य उल्लेखं कृतवान्। तस्य कविकर्म बहु स्पष्टं विद्यते। अनेकानि स्वरचितपद्यानि ध्वन्यालोके उदाहृतानि सन्ति। रूपकध्वनये समुद्धृतं तस्य पद्यं वस्तुतः काव्यस्य आदर्शरूपं प्रस्तौति। तद्यथा लावण्यकान्तिपरिपूरितदिङ्मुखेऽस्मिन् स्मेरेधुना तव मुखे तरलातयाक्षि क्षोभं यदेति न मनागपि तेन मन्ये सव्यक्तमेव जडराशिरयं पयोधिः। विरोधध्वनेः उदाहरणं सर्वैकशरण्यमक्षय्यमधीशमीशं धियां हरिं कृष्णं चतुरात्मानं निष्क्रियमरिमथनं नमतचक्रधरम्। विषमबाणलीला नामकस्य प्राकृतग्रन्थस्य अधोलिखितम् उदाहरणं यत्र अर्थान्तरन्यासे कविकर्मणः उज्ज्वलः परिपाकः अन्तर्गर्भितः। तालाजाअन्दिगुणा जादाते सहि अहेयि धेप्पन्ति रैकिरणानुगृहीतानि भवन्ति कमलायि कमलायि तदा जायन्ते गुणा यदा ते सहृदयैर्गृह्यन्ते रविकिरणानुगृहीतानि भवन्ति कमलानि कमलानि। एवं आनन्दवर्धनः बहुभाषावित् श्रेष्ठः कविः वर्तते। चित्रबन्धरचनादिशा आनन्दवर्धनस्य देवीशतकं प्रसिद्धम् एव। तस्य काव्यशास्त्रीयः ग्रन्थः अपि कवित्वपूर्णः एव प्राप्यते। प्रायः कारिकाप्रकथने अनुष्टुप् आर्या छन्दसोः प्रयोगः भवति, किन्तु ध्वन्यालोके महाकाव्येषु प्रयुज्यमानानि शार्दूलविक्रीडितशिखरिणि उपजाति प्रभृतीनि छन्दांसि प्रयुङ्क्ते। अयम् आचार्यः तादृशं वैशिष्ट्यं दधाति। एतेन अस्य कवित्वं स्फुटमेव। आनन्दवर्धनस्य आचार्यत्वं काव्यान्तस्तत्त्वचिन्तनमालायां ध्वन्यालोकः मध्यमणिसुमेरुः इव विद्यते। ध्वन्यालोकं विरच्य काव्यरचनायाः सर्वस्वभूतस्य व्यङ्ग्यार्थस्य तथा च तस्य व्यञ्जकस्य शब्दस्य अर्थस्य च महत्त्वं प्रतिपादितं। सहृदयाः ध्वनितत्त्वेन परिचिताः अभवन्। ध्वनिविरोधिनाम् उचितम् उत्तरं ध्वनिकारेण आदायि व्यञ्जनाव्यापारः व्यञ्जकवर्णपदादिदृष्ट्या भेदोपभेदसहितं विस्तृतं सोदाहरणं च निरूपितं। काव्ये व्यञ्जनावृत्तेः अनिवार्यत्वं प्रमाणीकृतं। गुण रीति रस अलङ्कारादीनां काव्येषु समुचितं स्थानं निर्धारितं। रसावेशस्य व्यवस्थायां रसस्य विरोध अविरोधयोः परिहारः कृतः। कविप्रतिभया सह ध्वनेः अविनाभावसम्बन्धः अवधारितः। काव्यजगति नवीनत्वम् आनेतुं ध्वनियुक्तरचनानां महत्त्वम् आरेखितं। काव्यालोचनायाः नितान्तं सूक्ष्मं नूतनं च वर्त्म समालोकितम्। आनन्दवर्धनः श्रेष्ठः सहृदयः, लब्धपरमार्थः दार्शनिकः, परमभक्तः आचार्यश्च आसीत्। तत्कथनम् एव अत्र प्रमाणं। या व्यापारवती रसान् रसयितुं काचित् कवीनां न वा
दृष्टिर्या परिनिष्ठितार्थविषयोन्मेषा च वैपश्चिति ते द्वे अप्यवलम्ब्य विश्वमखिलं निर्वर्णयन्तो वयं श्रान्ता नैव च लब्धमब्धिशयन तद्भक्तितुल्यं सुखम्। आनन्दवर्धनस्य दर्शनं पाण्डित्यं च विचारयामः। आनन्दवर्धनः भगवतत्त्व, अविद्या, सदसत्तत्व, अव्यक्ततत्व, पुरुषार्थादीनां यथावसरं चर्चां करोति तदा तस्य दार्शनिकं ज्ञानं स्फुटीभवति। स मोक्षं भगवत्प्राप्तिसाधनं प्रतिपादयति, क्वचिच्च भगवत्प्राप्तेः उपायमपि कथयति। चतुर्थे उद्योते महाभारतस्य अंगिरस प्रतिपादनावसरे यथा पाण्डवादि चरितवर्णनस्यापि वैराग्यजननतात्पर्यात् वैराग्यस्य च मोक्षमूलकत्वात् मोक्षस्य च भगवत्प्राप्त्युपायत्वेन मुख्यतया गीतादिषु प्रदर्शितत्वात् परब्रह्मप्राप्त्युपायत्वमेव परम्परया। दार्शनिकस्य क्षेत्रस्य अन्यतत्त्वानि अपि स जानाति। स मीमांसायाः शब्दार्थयोः मध्ये औत्पत्तिकसम्बन्धस्यापि चर्चां करोति। अभिधा लक्षणा भक्तिगुणवृत्तिप्रभृतीनां विविधरूपेण उल्लेखमपि प्रमाणयति। स स्वयुगस्य निष्पन्नसाधनायाः गूढग्रन्थीनां रहस्यवेत्ता अस्ति। एतादृग्ज्ञानं विना शास्त्रविचारः न सम्भाव्यते। व्याकरणशास्त्रस्य स परमः भक्तः। व्याकरणं स प्रथमं दर्शनं मनुते। ध्वनिः इति शब्दः तस्मादेव गृहीतः। ध्वन्यालोके प्रथमकारिकायां वृत्तौ बुधैः काव्यतत्त्वविद्भिः काव्यं ध्वनिरिति संहितम्। अत्र बुधैः इत्यस्य वैयाकरणैः इति अर्थः न केवलं कृतः किन्तु त्रयोदश्यां कारिकायां सूरिभिः कथितः इति विद्वत् उपज्ञेयमुक्तिः न तु यथा कथञ्चित् प्रवृत्तेति प्रतिपाद्यते। प्रथमे हि विद्वांसो वैयाकरणाः व्याकरणमूलत्वात् सर्वविद्यानां ते च श्रूयमाणेषु पदेषु ध्वनिरिति व्यवहरन्ति। तथैव अन्यैः तन्मतानुसारिभिः सूरिभिः काव्यतत्त्वार्थदर्शिभिः वाच्यवाचकसम्मिश्रः शब्दात्मा काव्यम् इति व्यपदेश्यः। उपव्यञ्जकत्वसाम्यात् ध्वनिः इति उक्तः। ध्वन्यालोके रसवैशिष्ट्यप्रतिपादने प्रोक्तं यत् दृष्टपूर्वपदार्थाः अपि रसयोगेन वसन्तर्तुवृक्षसदृशाः न वा भान्ति। वस्तुतः काव्यवाक् भिन्ना भवति। लोकव्यवहारस्य या भाषा सा सामान्य दृश्यमान जगद्बोधिका भवति। काव्यभाषा वक्रोक्तियुक्ता अभिव्यञ्जनायुक्ता भवति। यत्र विधिवाक्ये अपि निषेधबोधः निषेधे चापि क्वचित् विधिः अवगम्यते। यथा उक्तं शिवलीलार्णवे यानेव शब्दान् वयमालपामो यानेव शब्दान् वयमुल्लिखामः तैरेव विन्यासविशेषभव्यैः सम्मोहयन्ते कवयो जगन्ति। वक्रोक्तियो यत्र विभूषणानि वाक्यार्थबोधः परमप्रकर्षः अर्थेषु बोधेष्वभिधैव दोषः सा काचिदन्या सरणिः कवीनां। तत्रान्तरेषु प्रतिपाद्यमानास्ते ते पदार्था ननु ते तयेव निर्वेदभीषोकजुगुप्सितान्यप्यायान्ति साहित्यपथे रसत्वं। सम्प्रति अधीतस्य पाठस्य निष्कर्षं प्रस्तौमि। वस्तुतः आनन्दवर्धनात् प्राक् काव्यतत्त्वविद्भिः यावन्ति काव्यालादकतत्त्वानि गुणरीतिरसादीनि प्रतिपादितानि तानि सर्वाणि ध्वनिकाव्यप्रकारे समन्वितानि आनन्दवर्धनाचार्येण। रसध्वनिः, अलङ्कारध्वनिः, वस्तुध्वनिः इति रूपेण ध्वनेः त्रैविध्यं प्रतिपाद्य नवा कापि सरणिः उद्भाविता। वर्णे, पदे, वाक्ये, प्रबन्धे च सर्वत्र ध्वनेः अवस्थितिः अन्वेषिता।
प्रतिष्ठापिता च। रसेन सह ध्वनेः अन्तः सम्बन्धः अपि अवधारितः। कुन्तको यद्यपि वक्रोक्तिदिशा काव्ये विचारं करोति तां च प्रसिद्धाभिधा व्यतिरेकिणी विचित्रैवाभिधा इति कथयति, किन्तु ध्वनिकारसदृशम् एव वर्णे पदे वाक्ये प्रबन्धे च वक्रोक्तिं स्वीकृत्य तद्विमाननं क्रियते। अतः आनन्दवर्धनः पूर्वान् आद्रियते, नूतनान् भृशं प्रेरयति, नात्र काचित् संशीतिः। धन्यवादः।